ओम नैवेद्यां निवेदयामि अन्नं ब्रह्मं परमात्मनन्नादिदेव कल्विमानि भूतानि जायन्ते अन्यात्मदेव शुद्धोदकं जलं समर्पयामि प्राणाय सौदनाय समनाय तपनाय तव्यनाय अमृताधिपतय ओम अतः पुरुषो हवै नारायणाय कामयतः प्रजा सृजयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च तम्बाय ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणादादित्या रुद्रवसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते ओमथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः भावा पृथिव्यौ च नारायणः कालश्च नारायणः दीशश्च नारायणः ऊर्ध्वश्च नारायणं दिव्याः शिल्पिकाराय विश्वकर्मणाय क्षितां पुष्पाञ्जलि च प्रतिगृहातमम् आवाहयामि तां सम्पूजयामि नमो नारायणाय